पितृगणाय विद्महे जगत्धारिणी धीमहि तन्नः पितृः प्रचोदयात्। ॐ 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 पितृगणाय विद्महे जगत्धारिणी धीमहि तन्नः पितृः प्रचोदयात्।
ॐ पितृगणाय विद्महे जगत्धारिणे धीमहि तन्नः पितृः प्रचोदयात्। ॐ पितृगणाय विद्महे जगत्धारिणे धीमहि तन्नः पितृः प्रचोदयात्। ॐ पितृगणाय विद्महे जगत्धारिणे धीमहि तन्नः पितृः प्रचोदयात्। ॐ पितृगणाय विद्महे जगत्धारिणे धीमहि तन्नः पितृः प्रचोदयात्। ॐ पितृगणाय विद्महे जगत्धारिणे धीमहि तन्नः पितृः प्रचोदयात्। ॐ पितृगणाय विद्महे जगत्धारिणे धीमहि तन्नः पितृः प्रचोदयात्। ॐ पितृगणाय विद्महे जगत्धारिणे धीमहि तन्नः पितृः प्रचोदयात्। ॐ पितृगणाय विद्महे जगत्धारिणे धीमहि तन्नः पितृः प्रचोदयात्। ॐ पितृगणाय विद्महे जगत्धारिणे धीमहि तन्नः पितृः प्रचोदयात्। ॐ पितृगणाय विद्महे जगत्धारिणे धीमहि तन्नः पितृः प्रचोदयात्। ॐ पितृगणाय विद्महे जगत्धारिणे धीमहि तन्नः पितृः प्रचोदयात्। ॐ पितृगणाय विद्महे जगत्धारिणे धीमहि तन्नः पितृः प्रचोदयात्। ॐ पितृगणाय विद्महे जगत्धारिणे धीमहि तन्नः पितृः प्रचोदयात्। ॐ पितृगणाय विद्महे जगत्धारिणे धीमहि तन्नः पितृः प्रचोदयात्। ॐ पितृगणाय विद्महे जगत्धारिणे धीमहि तन्नः पितृः प्रचोदयात्। ॐ पितृगणाय विद्महे जगत्धारिणे धीमहि तन्नः पितृः प्रचोदयात्। ॐ पितृगणाय विद्महे जगत्धारिणे धीमहि तन्नः पितृः प्रचोदयात्। ॐ पितृगणाय विद्महे जगत्धारिणे धीमहि तन्नः पितृः प्रचोदयात्। ॐ पितृगणाय विद्महे जगत्धारिणे धीमहि तन्नः पितृः प्रचोदयात्। ॐ पितृगणाय विद्महे जगत्धारिणे धीमहि तन्नः पितृः प्रचोदयात्। ॐ पितृगणाय विद्महे जगत्धारिणे धीमहि तन्नः पितृः प्रचोदयात्। ॐ पितृगणाय विद्महे जगत्धारिणे धीमहि तन्नः पितृः प्रचोदयात्। ॐ पितृगणाय विद्महे जगत्धारिणे धीमहि तन्नः पितृः प्रचोदयात्। ॐ पितृगणाय विद्महे जगत्धारिणे धीमहि तन्नः पितृः प्रचोदयात्। ॐ पितृगणाय विद्महे जगत्धारिणे धीमहि तन्नः पितृः प्रचोदयात्। ॐ पितृगणाय विद्महे जगत्धारिणे धीमहि तन्नः पितृः प्रचोदयात्। ॐ पितृगणाय विद्महे जगत्धारिणे धीमहि तन्नः पितृः प्रचोदयात्। ॐ पितृगणाय विद्महे जगत्धारिणे धीमहि तन्नः पितृः प्रचोदयात्। ॐ पितृगणाय विद्महे जगत्धारिणे धीमहि तन्नः पितृः प्रचोदयात्। ॐ पितृगणाय विद्महे जगत्धारिणे धीमहि तन्नः पितृः प्रचोदयात्। ॐ पितृगणाय विद्महे जगत्धारिणे धीमहि तन्नः पितृः प्रचोदयात्। ॐ पितृगणाय विद्महे जगत्धारिणे धीमहि तन्नः पितृः प्रचोदयात्। ॐ पितृगणाय विद्महे जगत्धारिणे धीमहि तन्नः पितृः प्रचोदयात्। ॐ पितृगणाय विद्महे जगत्धारिणे धीमहि तन्नः पितृः प्रचोदयात्। ॐ पितृगणाय विद्महे जगत्धारिणे धीमहि तन्नः पितृः प्रचोदयात्। ॐ पितृगणाय विद्महे जगत्धारिणे धीमहि तन्नः पितृः प्रचोदयात्।
ॐ पितृगणाय विद्महे जगत्धारिणी धीमहि तन्नः पितृः प्रचोदयात्। ॐ पितृगणाय विद्महे जगत्धारिणी धीमहि तन्नः पितृः प्रचोदयात्। ॐ पितृगणाय विद्महे जगत्धारिणी धीमहि तन्नः पितृः प्रचोदयात्। ॐ पितृगणाय विद्महे जगत्धारिणी धीमहि तन्नः पितृः प्रचोदयात्। ॐ पितृगणाय विद्महे जगत्धारिणी धीमहि तन्नः पितृः प्रचोदयात्। ॐ पितृगणाय विद्महे जगत्धारिणी धीमहि तन्नः पितृः प्रचोदयात्। ॐ पितृगणाय विद्महे जगत्धारिणी धीमहि तन्नः पितृः प्रचोदयात्। ॐ पितृगणाय विद्महे जगत्धारिणी धीमहि तन्नः पितृः प्रचोदयात्। ॐ पितृगणाय विद्महे जगत्धारिणी धीमहि तन्नः पितृः प्रचोदयात्। ॐ पितृगणाय विद्महे जगत्धारिणी धीमहि तन्नः पितृः प्रचोदयात्। ॐ पितृगणाय विद्महे जगत्धारिणी धीमहि तन्नः पितृः प्रचोदयात्। ॐ पितृगणाय विद्महे जगत्धारिणी धीमहि तन्नः पितृः प्रचोदयात्। ॐ पितृगणाय विद्महे जगत्धारिणी धीमहि तन्नः पितृः प्रचोदयात्। ॐ पितृगणाय विद्महे जगत्धारिणी धीमहि तन्नः पितृः प्रचोदयात्। ॐ पितृगणाय विद्महे जगत्धारिणी धीमहि तन्नः पितृः प्रचोदयात्। ॐ पितृगणाय विद्महे जगत्धारिणी धीमहि तन्नः पितृः प्रचोदयात्। ॐ पितृगणाय विद्महे जगत्धारिणी धीमहि तन्नः पितृः प्रचोदयात्। ॐ पितृगणाय विद्महे जगत्धारिणी धीमहि तन्नः पितृः प्रचोदयात्। ॐ पितृगणाय विद्महे जगत्धारिणी धीमहि तन्नः पितृः प्रचोदयात्। ॐ पितृगणाय विद्महे जगत्धारिणी धीमहि तन्नः पितृः प्रचोदयात्। ॐ पितृगणाय विद्महे जगत्धारिणी धीमहि तन्नः पितृः प्रचोदयात्। ॐ पितृगणाय विद्महे जगत्धारिणी धीमहि तन्नः पितृः प्रचोदयात्। ॐ पितृगणाय विद्महे जगत्धारिणी धीमहि तन्नः पितृः प्रचोदयात्। ॐ पितृगणाय विद्महे जगत्धारिणी धीमहि तन्नः पितृः प्रचोदयात्। ॐ पितृगणाय विद्महे जगत्धारिणी धीमहि तन्नः पितृः प्रचोदयात्। ॐ पितृगणाय विद्महे जगत्धारिणी धीमहि तन्नः पितृः प्रचोदयात्। ॐ पितृगणाय विद्महे जगत्धारिणी धीमहि तन्नः पितृः प्रचोदयात्। ॐ पितृगणाय विद्महे जगत्धारिणी धीमहि तन्नः पितृः प्रचोदयात्। ॐ पितृगणाय विद्महे जगत्धारिणी धीमहि तन्नः पितृः प्रचोदयात्। ॐ पितृगणाय विद्महे जगत्धारिणी धीमहि तन्नः पितृः प्रचोदयात्। ॐ पितृगणाय विद्महे जगत्धारिणी धीमहि तन्नः पितृः प्रचोदयात्। ॐ पितृगणाय विद्महे जगत्धारिणी धीमहि तन्नः पितृः प्रचोदयात्। ॐ पितृगणाय विद्महे जगत्धारिणी धीमहि तन्नः पितृः प्रचोदयात्। ॐ पितृगणाय विद्महे जगत्धारिणी धीमहि तन्नः पितृः प्रचोदयात्। ॐ पितृगणाय विद्महे जगत्धारिणी धीमहि तन्नः पितृः प्रचोदयात्। ॐ पितृगणाय विद्महे जगत्धारिणी धीमहि तन्नः पितृः प्रचोदयात्।